ऐतरेयोपनिषत् द्वितीयोऽध्यायः प्रथमखण्डः। ॐ पुरुषेह वा अयमादितो पुरुषेह वा अयमादितो पुरुषेह वा अयमादितो गर्भो भवति यदेतद्रेतः गर्भो भवति यदेतद्रेतः गर्भो भवति यदेतद्रेतः तदेतत्सर्वेभ्योऽङ्गेभ्यस्तेजः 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 सम्भूतमात्मन्येवात्मानं बिभर्ति सम्भूतमात्मन्येवात्मानं बिभर्ति सम्भूतमात्मन्येवात्मानं बिभर्ति तद्यदा स्त्रियां सिञ्चत्यथैनज् जनयति तद्यदा स्त्रियां सिञ्चत्यथैनज् जनयति तद्यदा स्त्रियां सिञ्चत्यथैनज् जनयति तदस्य प्रथमं जन्म तदस्य प्रथमं जन्म तदस्य प्रथमं जन्म। ॐ पुरुषेह वा अयमादितो गर्भो भवति यदेतद्रेतः तदेतत्सर्वेभ्योऽङ्गेभ्यस्तेजः सम्भूतमात्मन्येवात्मानं बिभर्ति तद्यदा स्त्रियां सिञ्चत्यथैनज् जनयति तदस्य प्रथमं जन्म तत्स्त्रिया आत्मभूयं गच्छति तत्स्त्रिया आत्मभूयं गच्छति तत्स्त्रिया आत्मभूयं गच्छति यथा स्वमङ्गं तथा यथा स्वमङ्गं तथा यथा स्वमङ्गं तथा तस्माद् एनां न हीनस्ति तस्माद् एनां न हीनस्ति तस्माद् एनां न हीनस्ति सास्यैतमात्मानमत्र गतं भावयति सास्यैतमात्मानमत्र गतं भावयति सास्यैतमात्मानमत्र गतं भावयति तत्स्त्रिया आत्मभूयं गच्छति यथा स्वमङ्गं तथा तस्माद् एनां न हीनस्ति सास्यैतमात्मानमत्र गतं भावयति सा भावयित्री भावयितव्या भवति सा भावयित्री भावयितव्या भवति सा भावयित्री भावयितव्या भवति तं स्त्रीगर्भं बिभर्ति तं स्त्रीगर्भं बिभर्ति तं स्त्रीगर्भं बिभर्ति सोऽग्र एव कुमारं जन्मनोऽग्रे सोऽग्र एव कुमारं जन्मनोऽग्रे सोऽग्र एव कुमारं जन्मनोऽग्रे अधिभावयति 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 स यत्कुमारं जन्मनोऽग्रे स यत्कुमारं जन्मनोऽग्रे स यत्कुमारं जन्मनोऽग्रे अधिभावयत्यात्मानमेव
अधिभावयत्यात्मानमेव अधिभावयत्यात्मानमेव तद्भावयत्येषां लोकानां सन्तत्या तद्भावयत्येषां लोकानां सन्तत्या तद्भावयत्येषां लोकानां सन्तत्या एवं सन्तता हि मे एवं सन्तता हि मे एवं सन्तता हि मे लोकास्तदस्य द्वितीयं जन्म लोकास्तदस्य द्वितीयं जन्म लोकास्तदस्य द्वितीयं जन्म सा भावयित्री भावयितव्या भवति तं स्त्रीगर्भं बिभर्ति सोऽग्र एव कुमारं जन्मनोऽग्रेऽधिभावयति स यत्कुमारं जन्मनोऽग्रेऽधिभावयत्यात्मानमेव तद्भावयत्येषां लोकानां सन्तत्या एवं सन्तता हि मे लोकास्तदस्य द्वितीयं जन्म सोऽस्यायमात्मा पुण्येभ्यः सोऽस्यायमात्मा पुण्येभ्यः सोऽस्यायमात्मा पुण्येभ्यः कर्मभ्यः प्रतिधीयते कर्मभ्यः प्रतिधीयते कर्मभ्यः प्रतिधीयते अथास्यायम् इतर आत्मा अथास्यायम् इतर आत्मा अथास्यायम् इतर आत्मा कृतः कृत्यो वयोगतः प्रैति कृतः कृत्यो वयोगतः प्रैति कृतः कृत्यो वयोगतः प्रैति स इतः प्रयन्नेव पुनर्जायते स इतः प्रयन्नेव पुनर्जायते स इतः प्रयन्नेव पुनर्जायते तदस्य तृतीयं जन्म तदस्य तृतीयं जन्म तदस्य तृतीयं जन्म सोऽस्यायमात्मा पुण्येभ्यः कर्मभ्यः प्रतिधीयते अथास्यायम् इतर आत्मा कृतः कृत्यो वयोगतः प्रैति स इतः प्रयन्नेव पुनर्जायते तदस्य तृतीयं जन्म तदुक्तं ऋषिणा गर्भे तदुक्तं ऋषिणा गर्भे तदुक्तं ऋषिणा गर्भे नुसन्नन्वे एषामवेदमहं नुसन्नन्वे एषामवेदमहं नुसन्नन्वे एषामवेदमहं देवानां जनिमानि विश्वा देवानां जनिमानि विश्वा देवानां जनिमानि विश्वा शतं मा पुर आयसीररक्षन्नधः शतं मा पुर आयसीररक्षन्नधः शतं मा पुर आयसीररक्षन्नधः श्येनो जवसा निरदीयमिति श्येनो जवसा निरदीयमिति श्येनो जवसा निरदीयमिति गर्भ एवैतच्छयानो गर्भ एवैतच्छयानो गर्भ एवैतच्छयानो
वामदेव एवमुवाच वामदेव एवमुवाच वामदेव एवमुवाच तदुक्तं ऋषिणा गर्भेऽनुसन्नन्वे येषामवेदमहं देवानां जनिमाणि विश्वा शतं मा पुर आयसीररक्षन्नधश्येनो जवसा निरदीयमिति गर्भ एवैतच्छयानो वामदेव एवमुवाच स एवं विद्वान् अस्माच्छरीरभेदाद् स एवं विद्वान् अस्माच्छरीरभेदाद् स एवं विद्वान् अस्माच्छरीरभेदाद् ऊर्ध्व उत्क्रम्यामुष्मिन् ऊर्ध्व उत्क्रम्यामुष्मिन् ऊर्ध्व उत्क्रम्यामुष्मिन् स्वर्गे लोके सर्वान् कामानाप्त्वा स्वर्गे लोके सर्वान् कामानाप्त्वा स्वर्गे लोके सर्वान् कामानाप्त्वा अमृतः समभवत् समभवत् अमृतः समभवत् समभवत् अमृतः समभवत् समभवत् स एवं विद्वान् अस्माच्छरीरभेदाद् ऊर्ध्व उत्क्रम्यामुष्मिन् स्वर्गे लोके सर्वान् कामानाप्त्वामृतः समभवत् समभवत्।